ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। सर्वेभ्यो नमांसि। महाकाव्यव्याख्यानमालायाः एतद्दिवसीयोपाख्याने भवतां समेषामपि स्वागतं व्याहरामि। शिशुपालवधमहाकाव्यस्य नवमसर्गव्याख्यानं सम्प्रति प्रचलद्विद्यते। सूर्यास्तं वर्णयन् महाकविर्माघः इत्थमाह। अविभाव्यतारकमदृष्टहिमद्युतिबिम्बमस्तमितभानुनभः विरतोरुतापम् अतमिस्रम् अभात् अपदोषतैव विगुणस्य गुणः इति। अत्र प्रधानं वाक्यं तु एवं विद्यते। नभः आकाशम् अभात् शुशुभे इति प्रधानं वाक्यं। कीदृशं नभः? अविभाव्यतारकं, तारकाणि नक्षत्राणि अविभावयितुं द्रष्टुं न शक्यन्ते इति तात्पर्यम्। अतः अदृश्यमाननक्षत्रम् इति तात्पर्यम्। पुनः कीदृशं नभः? अदृष्टहिमद्युतिबिम्बं, हिमद्युतेः चन्द्रस्य बिम्बम् अदृष्टं न दृश्यते तादृशम् अपश्यमान अदृश्यमानचन्द्रबिम्बवत् आकाशम्। पुनः कीदृशम्? अस्तमितभानु, अस्तङ्गतसूर्यबिम्बवत् आसीत् इत्यर्थः। पुनः विरतोरुतापम्, उरुतापम् उष्णत्वम् इत्यर्थः। महान् निदाघः इति तात्पर्यम्। तच्च विरतम् अस्ति, विश्रान्तम् अस्ति, अतः विश्रान्तगुरुनिदाघम्। अतमिस्रं, तमिस्रम् अन्धकारः, तद्रहितम् इत्यर्थः, अन्धकाररहितम्। एतादृशं नभः अभात्, अभात् अर्थात् शुशुभे इति। उक्तमर्थम् अर्थान्तरन्यासेन दृढयति यत् विगुणस्य अर्थात् निर्गुणस्य इत्यर्थः। विगतो गुणः यस्मात् सः विगुणः। अत्र आकाशस्य विगुणः इति पदेन अत्र व्यवहारः कृतः। विगुणस्य अपदोषता एव, अपदोषता दोषराहित्यमेव गुणः भवति इति तात्पर्यम्। गुणहीनस्यापि पुंसः निर्दोषत्वमेव गुणः भवति। इदञ्च प्रायेण तत्र सर्वेषु शास्त्रेषु एतादृशो नियमः स्वीक्रियते यत् गुणाभावेपि दोषाभावः एव गुणत्वेन स्वीक्रियते इति। एवमेव अत्र यद्यपि कश्चन गुणः एतावत्पर्यन्तं सन्ध्याकालीन गगनस्य न वर्णितं, तथापि दोषाभावत्वं दोषराहित्यं यद्वर्णितं तदेव तत्कालस्य गुणत्वेन सम्भाव्यते इति अस्य श्लोकस्य तात्पर्यम् अनुसन्धेयम्। अन्यत् सर्वं स्पष्टमस्ति, अग्रे सरामः। रुचिधाम्नि भर्तरि भृशं विमलाः परलोकमभ्युपगते विविशुः ज्वलनं त्विषः कथमिवेतरथा सुलभोऽन्यजन्मनि स एव पतिः इति। त्विषः अर्थात् कान्तयः, रश्मयः ज्वलनम् अग्निं विविशुः प्रविष्टाः, प्रविविशुः प्रवेशं कृतवत्यः। कदा इति चेत् रुचिधाम्नि, सूर्ये भर्तरि, स्वभर्तृरूपे सूर्ये परलोकमभ्युपगते अर्थात् अन्यं लोकं गते इत्यर्थः। अर्थात् अस्तमिते सति। कीदृशाः त्विषः इति चेत् भृशम् अत्यन्तं विमलाः शुद्धाः। एतादृशः त्विषः तत्र ज्वलनं विविशुः, अग्निं प्रविष्टाः इति। तत्र प्रायः उक्तिरपि एवं विद्यते यत् रात्रौ दिनान्ते निहितं तेजः सवित्रेव हुताशनः इति। दिनान्ते, दिवसावसाने रश्मयः अथवा प्रकाशः सूर्यं विहाय अग्निं प्रविशन्ति इति तत्र प्रसिद्धिर्विद्यते। अत्र इदानीम् उक्तमर्थं समर्थयति, किन्तु न
सामान्यविषयेण, अतः अत्र अर्थान्तरन्यासो नास्ति, किन्तु काव्यलिङ्गत्वरूपः अलङ्कारः विद्यते। तत् कथमिति चेदाह इतरथा एवं न भवति चेत् अन्यजन्मनि अपरस्मिन् जन्मनि कथं स एव पतिः, सः एव सूर्यः एव पतिः भर्ता कथं स्यात्, न स्यादित्यर्थः। अत्र या खलु सती भवति सा प्रायेण पत्युः निधने सति स्वयमपि ज्वलनम् अग्निं प्रविशति। अग्निप्रवेशेनैव अपरस्मिन्नपि जन्मनि तमेव पतित्वेन सा प्राप्नोति। अतः एव इमाः त्विषः अपि कान्तयोऽपि सूर्ये अस्तङ्गते सति स्वयं अग्निं प्रविविशुः। अग्निप्रवेशेन शुद्धा भूत्वा पुनः अपरस्मिन् जन्मनि अर्थात् अपरस्मिन् दिने अग्रिमे दिवसे सूर्ये उदिते सति सूर्यमेव पतित्वेन एताः त्विषः आप्नुवन्ति इति काव्यलिङ्गालङ्कारः विद्यते। शोभनम् इदं पद्यं विद्यते इति मन्तव्यम्। अन्यत् सर्वं स्पष्टमस्ति। अग्रे सरामः। विहिताञ्जलिर्जनतया दधति विकसत्कुसुम्भकुसुमारुणतां चिरमुज्झितापि तनुरौज्झदसौ न पितृप्रसूः प्रकृतिमात्मभुवः। इतः आरभ्य सन्ध्यायाः प्रादुर्भावं वर्णयति। आत्मभुवः ब्रह्मणः असौ तनुः इयं मूर्तिः प्रकृतिं न औज्झत्, स्वभावं न मुमोच, स्वभावं न मुमोच, न तुत्याज। का इयं तनुः ब्रह्मणः आत्मभुवः तनुः का इति चेत् पितृप्रसूः इति उक्तम्। आत्मभुवः तनुः पितृप्रसूः अर्थात् सन्ध्या इत्यर्थः। तत्र अमरकोशकारेण तु स्पष्टतया उक्तं सायं सन्ध्या पितृप्रसूः इति। पितॄन् प्रसूते इति पितृप्रसूः। तत्र भविष्यत्पुराणस्यापि वचनम् एवं विद्यते इति मल्लिनाथेन उक्तं। पितामहः पितॄन् सृष्ट्वा मूर्तिं ताम् उत्ससर्जः, सा प्रातः सायमागत्य सन्ध्यारूपेण पूज्यते इति। अतः ब्रह्मणः मूर्तिरूपा इयं सन्ध्या विद्यते। पितॄंश्च इयं प्रसूते, अतः पितृप्रसूः इति सायं सन्ध्यायाः नामधेयं विद्यते। एतादृशी ब्रह्मणः मूर्तिरूपिणी पितृप्रसूः सायं सन्ध्या प्रकृतिं स्वभावं न औज्झत्, न तत्याज, न मुमोच इत्यर्थः। कीदृशी तनुः इति चेत् चिरमुज्झितापि, चिरं बहुकालं यावत् त्यक्ता अपि। यतोहि ब्रह्मणा तादृशी तनुः परित्यक्ता खलु, चिरम् उज्झितापि असौ न औज्झत् इति अत्र शब्दालङ्कारकरणाय एवं पदप्रयोगः कृतः। अस्तु, कीदृशी तनुः इति चेदाह विकसत्कुसुम्भकुसुमारुणतां दधति धारयन्ति। किं धारयन्ति? अरुणतां रक्तवर्णत्वं धारयन्ति। कीदृशं रक्तवर्णम् इति चेदाह विकसत्कुसुम्भकुसुमवत्। विकसत् प्रफुल्लकुसुम्भः इति पुष्पविशेषः। प्रफुल्लकुसुम्भपुष्पसदृश अरुणवर्णतां दधति धारयन्ति। तत् कथं धारयन्ति विद्यते इति चेत् सा खलु पूर्वमेव ब्रह्मणा उज्झिता, तत् कथं धारयितुं शक्नोति सा इति चेत् जनतया जनसमूहेन विहिताञ्जलिः कृताञ्जलिः इत्यर्थः। विहिताञ्जलिः कृताञ्जलिः रक्तपुष्प अर्घ्यप्रदानेन समन्ताद् रक्तवर्णात्मिका इयं सन्ध्या सञ्जाता विद्यते। एतादृशी सन्ध्या सायं सन्ध्या स्वभावं प्रकृतिम् अर्थात् स्वभावं न औज्झत्, न मुमोच, न तुत्याज इति अस्य श्लोकस्य तात्पर्यम् अवगन्तव्यम्। अन्यत् सर्वं स्पष्टमस्ति। एतावदेव उक्त्वा एतद्दिवसीयस्य उपाख्यानस्य मङ्गलं वितनोमि। धन्यवादाः।